श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डम् त्रयस्त्रिंशः सर्गः दाशरथि पराक्रमाश्रयम् जनस्थानवृत्तम् निवेदयन्ति शूर्पणखा रावणे राजगुणराहित्यम् आरोप्य सदस्थम् तमुपालपदे ततशूर्पणकाधीता रावणं लोकरावणं अमात्यमध्ये संक्रुद्धा परुषं वाक्यमब्रवीत् प्रमत्तः कामभाङ्गेषु स्वैरवृत्तो निरङ्कुशः समुत्पन्नं भयं घोरं भोतव्यं नावबुध्यसे सक्तं ग्राम्येषु भोगेषु कामवृत्तं महीपतिं लुब्धं न बहुमन्यन्ते श्मशानाग्निमिव प्रजाः स्वयं कार्याणि यः काले नानुतिष्ठति पार्थिवः स तु वै सह राज्येन तैश्च कार्यैर् विनश्यति अयुक्तचारं दुर्दशम् अमस्वाधीनं नराधिपं वर्जयन्ति नरा दूरा नदीपङ्कमिव द्विषाः येन रक्षन्ति व्ययं भस्वाधीनं नराधिपाः तेन वृद्ध्या प्रकाशन्ते गिरयः सागरे यथा आत्मवद्भविगृह्य आत्मभर्विगृह्य त्वं देव गन्धर्वदा दानवैः अयुक्तचारः चपलः कथं राजा भविष्यसि त्वं तु बालस्वभावश्च बुद्धिहीनश्च राक्षस ज्ञातव्यं तन्न जानीषे कथं राजा भविष्यसि येषां चाराश्च कोशाश्च नयश्च जयतां वर अस्वाधीना नरेन्द्राणां प्राकृतैस्ते जनैः समाः यस्मात् पश्यन्ति दूरस्यान् सर्वान् अर्थानराधिपाः चारेण तस्मादुच्यन्ते राजानो दीर्घद चक्षुषः अयुक्तचारं मन्ये त्वां प्राकृतैः सचिवैर्युतः स्वजनं च यतस्थानं निहतं नावबुध्यसे चतुर्दशसहस्राणि रक्षसां भीमकर्मणां हतान्येकेन रामेण खरश्च सह दूषणः ऋषीणामभयं दत्तं कृतक्षेमाश्च दण्डकाः दर्शितं च जनस्थानं रामेणाक्लिष्टकारिणा त्वं तु लुब्ध प्रमत्तश्च पराधीनश्च राक्षस विषये स्वे समुत्पन्नं यद्भयं नावबुध्यसे तीक्ष्णमल्प प्रदातारं प्रमत्तं गर्वितं शटं व्यसने सर्वभूतानि नाभिधावन्ति पार्थिवम् अतिमानिनमग्राह्यम् आत्मसंभावितं नरम् क्रोधनं व्यसने हन्ति स्वजनोऽपि नराधिपं नानुतिष्ठति कार्याणि भयेषु न बिभेति च क्षिप्रं राज्याच्युतो दीनस्मृणैस्तुल्यो भवेदिह शुष्ककाष्ठैर्भवेत् कार्यं लोष्टैरपि च पांसुभिः न तु स्थानात् परिभ्रष्टैः कार्यं स्यात् वसुधाधिपैः उपयुक्तं यथा वासः स्रजो वा मृदिता यथा एवं राज्यात् परिभ्रष्टः समर्थोऽपि निरर्थकः अप्रमत्तश्च यो राजा सर्वज्ञो विजितेन्द्रियः कृतज्ञो धर्मशीलश्च स राजा तिष्ठते चिरं नयनाभ्यां प्रसुप्तो वा जागर्ति नय चक्षुषा व्यक्तक्रोधप्रसादश्च स राजा पूज्यते जनैः त्वं तु रावण दुर्बुद्धिर्गुणैरेतैर्विवर्जितः यस्य ते विदितश्चारैः रक्षसां सुमहान् वदः परावमन्ता विषयेषु सङ्गवान् न देशकाल प्रविभागत तत्त्ववित् अयुक्तबुद्धिर्गुणदोषनिश्चये विपन्न राज्ये राज्यो न चिराद्विपस्
विपत्स्यते इति स्वदोषान् परिकीर्तितांस्तदतया समीक्ष्य बुद्ध्या क्षणदाचरेश्वरः धनेन दर्पेण बलेन चान्वितो विचिन्तयामास चिरं स रावणः। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे त्रयस्त्रिंशः सर्गः।